सूर्यकवचं श्रीभैरव उवाच यो देवदेवो भगवान् भास्करो महसां निधिः गायत्रीनायको भास्वान् सवितेति प्रगीयते तस्याहं कवचं दिव्यं व्रजपञ्जरकाभिदं सर्वमन्त्रमयं गुह्यं मूलविद्याहस्यकं सर्वपापापहं देवी दुःखदारिद्र्यनाशनं महाकुष्ठहरं पुण्यं सर्वरोगनिवर्हणं सर्वशत्रुसमूहग्नं संग्रामे विजयप्रदं सर्वतेजोमयं सर्वदेवदानवपूजितं रणे राजभये घोरे सर्वोपद्रवनाशनं मातृकावेष्टितं वर्म भैरवानन निर्गतं ग्रहपीडाहरं देवी सर्वसङ्कटनाशनं दारणादस्य देवेशि ब्रह्मालोकपितामहः विष्णुर्नारायणो देवी रणे दैत्याञ्जिष्यति शङ्करः सर्वलोकेषु वासवोऽपि दिवस्पतिः औषधीशः शशि देवी शिवोऽहं भैरवेश्वरः मन्त्रात्मकं परं वर्म सविदुः सारमुत्तमं यो धारयेद्भुजे मूर्ति रविवारे महेश्वरी स राजवल्लभो लोके तेजस्वी भैरिमर्दनः बहुर्नोक्तेन किं देवी कवचस्यास्य धारणात् इह लक्ष्मीदनारोग्य वृद्धिर्भवति नान्यथा परत्र परमा मुक्तिर्देवानामपि दुर्लभा कवचस्यास्य देवेशि मूलविद्यामयस्य च वज्रपञ्जर काक्यस्य मुनिर्ब्रह्मा समीरितः गायत्रं छन्दम् इत्युक्तं देवता सविता स्मृतः मायाबीजं शरत्शक्तिर्नमः कीलकमेश्वरी सर्वार्थसाधने देवी विनियोगः प्रकीर्तितः अथ सूर्यकवचम् ॐ अं आं ईं ईं शिरः पातु ॐ सूर्यो मन्त्रविग्रहः ॐ ॐ रुं रुं ललाटं मे हां रविः पातु चिन्मयः लुं लुं ऐं ऐं पातु नेत्रे ह्रीं ममारुण सारथिः ॐ ॐ अं अह श्रुति पातु सः सर्वजगदीश्वरः खं गं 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 पातु गण्डौ सूं सूरः सूरपूजितः चं छं जं झं च नासां मे पातु यारम् अर्यमा प्रभुः ठं ठं डं डं मुखं पायाद्यः योगीश्वरपूजितः तं थं दं धं गलं पातु नं नारायणवल्लभः पं फं बं बं मम स्कन्दौ पातु मम महसां निधिः यं रं लं वं भुजौ पातु मूलं सकनायकः शं शं सं सं पातु वक्षो मूलमन्त्रमयो ध्रुवः लं क्षः कृष्णीं सदा पातु ग्रहातो दिनेश्वरः ञं नं नं मं मे पातु पृष्ठं दिवसनायकः अं आं ईं ईं ऊं ऊं रुं रुं नाभिं पातु तमोपः लुं लुं ऐं ऐं ॐ औं अं अह लिङ्गमेव्याधग्रहेश्वरः खं गं गं घं छं छं जं झं कटिं भानुर्ममावतु ठं ठं डं डं थं थं दं धं जानु भास्वान् ममावतु पं फं बं भं यं रं लं वं जगे मेव्याद्विभाकरः शं शं सं हं लं शः पातु मूलं पादौ त्रैतनुः ञं ञं नं नं मं मे पातु सवितः सकलं वपुः सोमः पूर्वे च मां पातु भौमोग्रो मां सदावतु बुधो मां दक्षिणे पातु नैऋत्या गुररेव मात् पश्चिमे मां सितः पातु वायव्यां मां शनैश्चरः उत्तरे मां तमः पाया दैशान्यां मां शिखीततः ऊर्ध्वं मा पातु मिहिरो मां दस्तान् जगत्पतिः प्रभाते भास्करः पातु मध्याह्नि मां दिनेश्वरः सायं वेदप्रियः पातु निशीते विस्फुरापतिः सर्वत्र सवदा सूर्यः पातु मां चक्रनायकः रणे राजकुले द्यूते विधाते शत्रुसङ्कटे सङ्गामे च ज्वरे रोगे पातु मां सविता प्रभुः ॐ ॐ ॐ उत ॐ ॐ ॐ हंसमयः सूरोवतान्माभयात् ह्रां ह्रीं हूं हा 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 हसौ हस हसौ हंसोवता सर्वतः सह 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 समसा नृपाध्वनचरा चोरद्रणा सङ्कटात् पायान्मां कुलनायकोऽपि सविता ॐ ह्रीं ह सौः सर्वदा द्रां द्रीं ध्रुं ददनं तथा च तरणिर्बाबेर्यात् भास्करो रां ह्रीं रूं रुरुरुं रविज्वरभयात् कुष्ठाश्च शूलामयात् अं आं आं विविवीं महामयभयं मां पातु मार्ताण्डको
मूलव्याप्ततनुः सदावतु परमहंसः सहस्रांशुमान् अथ फलश्रुतिः इति श्रीकवचं दिव्यं व्रजपञ्जरकाभिदं सर्वदेवरहस्यं च मातृकामत्रवेष्टितं महारोगभयग्नं च पापग्नं मन्मुखोदितं गुह्यं यशस्करं पुण्यं सर्वश्रेयस्करं शिवे लिखित्वारबिबारे तु तिष्ये वा जन्मवे प्रिये अष्टगन्धेन दिव्येन सुधाक्षीरेण पार्वती अर्कक्षीरेण पुण्येन भूर्जत्वयि महेश्वरी कनकी काष्ठलेखन्या कवचं भास्करोदये श्वेतसूत्रेण रक्तेन श्यामेन वेष्टयद्गुटिं सुवर्णनाथ संवेष्ट धारयेन्मूर्ध्नि वा भुजे रणे रिम्पूजये देवी वादे सदसि जेष्यति राजमान्यो भवेन्नेत्यं सर्वतेजोमयो भवेत् कंठस्था पुत्रदा देवी कुच्चिस्था रोगनाशिनी शिरस्था गुटिका दिव्या राकलोकवशङ्करी भुजस्था धनदा नित्यं तेजो बुद्धिविवर्धिनी वन्द्यांबा काकवन्द्यांबा मृतवत्सा च याङ्गना कंठे साधारये नित्यं बहुपुत्रा प्रजायये यस्य देहे भवेन्नित्यं गुटिकैषा महेश्वरी महास्रानिद्रमुक्तानि ब्रह्मास्रादीनि पार्वती तदेहं प्राप्य व्यर्थानि भविष्यन्ति न संशयः त्रिकालं यः पठे नित्यं कवचं वज्रपञ्जरं तस्य सद्यो महादेवी सविता वरदो भवेत् अज्ञात्वा कवचं देवी पूजयेत् यस्र ईतनुं तस्य पूजार्जितं पुण्यं जन्मकोटिषु निष्फलं शतावर्तं पठेद्वर्म सप्ताम्यारभिवासरे महाकुष्ठार्दितो देवी मुच्यते नात्र संशयः निरोगः यः पठेद्वमं दरिद्रो व्रजपञ्जरं लक्ष्मीवाञ्छायते देवी सद्यः सूर्यप्रसादतः भक्त्या यः प्रपटे देवी कवचं प्रत्यहं प्रिये यः लोके श्रियं मुक्त्वा देहान्ते मुक्तिमाप्नुयात् इति श्रीरुद्रयामाले तन्त्रे श्रीदेवीरहस्ये वज्रपञ्चराख्याय सूर्यकवच निरूपणं त्रयस्त्रिंशः पटलः।